നമസ്കാരം ഗണേശ അഥർവ ശീർഷോപനിഷത്ത് നിത്യ ഉപാസനയ്ക്ക് ഉത്തമമായ ഒരു ഉപനിഷത്താണ് നിത്യവും ഗണേശ അഥർവ ശീർഷോപനിഷത്ത് ഉപാസിക്കുന്ന ഒരാൾക്ക് ജീവിതത്തിൽ യാതൊരു തരത്തിലുള്ള വിഘ്നങ്ങളും ഉണ്ടാവില്ല മാത്രമല്ല ജീവിതത്തിലെ സർവ ഐശ്വര്യങ്ങളും സമൃദ്ധിയും പ്രദാനം ചെയ്യുന്ന ഉത്തമമായ ഒരു ഉപനിഷത്താണ് ഗണേശ അഥർവ ശീർഷോപനിഷത്ത് ഹരി ഹി ഓ <Namaste> नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् हर्तासि त्वमेव सर्वम् हलितम् ब्रह्मासि त्वम् साक्षात् आत्मासि नित्यम् ऋतम् वच्मि सत्यम् वच्मि अवक्त्वम् माम् अववक्तारम् अवस्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्ताद अवा अव पुरस्तात् अवोत्तराताद् अवदक्षिणाताद् अवचोर्धाताद अवाधराताद सर्वतोमाम् पाहि पाहि समन्तात् त्वम् वाङ्मयत्वम् चिन्मयः त्वमानन्तमयत्वम् ब्रह्ममया त्वम् सच्चिदानन्दाद्वितीयोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि सर्वम् जगदिदम् तत्त्वो जायते सर्वम् जगदिदम् तत्त्वत्तिष्ठति सर्वम् जगदिदम् त्वयिलैमेष्यति सर्वम् जगदिदम् त्वयि प्रत्ययति त्वम् भूमिरापो अनिलो निलो नभा त्वम् चत्वारि वाक्पतानि त्वम् गुणत्रयातीतः अवस्थात्रयातीतः त्वम् देहत्रयातीतः त्वम् कालत्रयातीतः त्वम् मूलाधारस्थितोऽसि नित्यम् त्वम् शक्तित्रयात्मका त्वाम् योगिनोऽध्यायन्ति नित्यम् त्वम् ब्रह्म त्वम् विष्णो त्वम् रुद्र त्वमिन्द्र त्वमग्नि त्वम् वायुस्त्वम् सूर्यस्तम् चन्द्रमा त्वम् ब्रह्म भोर्भवः सुरोम् गणातिम् पूर्वमुचार्य वर्णातींस्तदनन्तरम् अनुस्वारपरतरम् अर्धेन्तुलसितम् तारेण रुद्धम् एतत्तव मनुःस्वरूपम् गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादःसन्दानम् संहिता सन्ति सैषा गणेशविद्यागणकर्षिः नृजद्गायत्री छन्तः श्रीमहागणपतिर्देवत ओम् गम् गणपतये नमः एकदन्ताय विद्महे वक्रदुण्टाय धीमहि तन्नो दन्तिप्रचोदयात् एकदन्तम् च दृहस्तम् पाशमङ्कुशधारिणम् अभयम् च वरदम् हस्तेर्विभ्राणम् मूषगद्वजम् रक्तम् लम्भोदरम् शुर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैसुपूजितम् भक्तानुकम्बिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च सृष्ट्यात् प्रकृते पुरुषाल्परम् एवम् ध्यायन्ति यो नित्यम् स योगिनाम् वरा नमो व्रातव्रतये नमो गणपतये नमः प्रमतपतये अस्तु लम्भोदराय एकदन्दाय विघ्नविनाशिने शिवसुताय श्रीवरतमूर्तये नमः श्रीमन्गणाधिपते नमः श्रीमन्गणाधिपते नमः श्रीमन्गणाधिपते नमः ॐ शान्ति शान्ति शान्तिः